अद्रिराज ज्येष्ठ पुत्र हे गणेश विघ्नहन। पद्मयुग्मदन्तललड्डू पात्रमाल्यहस्तक सिंहयुग्मवाहनस्थ भालनेत्रशोभित कल्पवृक्षदानदक्ष भक्तरक्ष रक्ष माम्। एकदन्तवक्रतुण्ड नागयज्ञसूत्रक सोमसूर्यवहिमेय मानमातृनेत्रक रत्नजालचित्रमाल भालचन्द्रशोभित कल्पवृक्षदानदक्ष भक्तरक्ष रक्ष माम्। वह्नि सूर्य सोमकोटि लक्षतेजसाधिक द्योतमान विश्वहेति विचिवर्गभासक विश्वकर्तृ विश्वभर्तृ विश्वहर्तृवन्दित कल्पवृक्षदानदक्ष भक्तरक्ष रक्ष माम्। स्वप्रभावभूतभव्य भाविभावभासक कालजालबद्ध वृद्ध बाललोकपालक ऋद्धिसिद्धिबुद्धिवृद्धि भुक्तिमुक्तिदायक कल्पवृक्षदानदक्ष भक्तरक्ष रक्ष माम्। मूषकस्थविघ्नभक्ष रक्तवर्णमाल्यधृन मोदकादिमोदितास्य देववृन्दवन्दित स्वर्णदिसुपुत्र रौद्ररूप दैत्यमर्दन कल्पवृक्षदानदक्ष भक्तरक्ष रक्ष माम्। ब्रह्म शम्भु विष्णु जिष्णु सूर्य सोमचारण देवदैत्य नागयक्ष लोकपाल संस्तुत ध्यानदान कर्म धर्म युक्त शर्मदायक कल्पवृक्षदानदक्ष भक्तरक्ष रक्ष माम्। आदिशक्तिपुत्र विघ्न राजभक्तशङ्कर दीनानाथ दीनलोक दैत्यदुःखनाशक अष्टसिद्धिदानदक्ष भक्तवृद्धिदायक कल्पवृक्षदानदक्ष भक्तरक्ष रक्ष माम्। शैवशक्तिसाङ्ख्ययोग शुद्धवादिकीर्तित बौद्धजैनसौरकार्म पाञ्चरात्रतर्कित वल्लभादिशक्तियुक्त देवभक्तवत्सल कल्पवृक्षदानदक्ष भक्तरक्ष रक्ष माम्। देवदेव विघ्ननाश देवदेव संस्तुत देवशत्रुदैत्यनाश जिष्णुविघ्नकीर्तित भक्तवर्गपापनाश बुद्धबुद्धिचिन्तित कल्पवृक्षदानदक्ष। भक्त रक्ष रक्ष मां। हे गणेश लोकपाल पूजितांघ्रियुग्मक धन्यलोक दैन्यनाश पाशराशिभेदक रम्य रक्त धर्म सक्त भक्त चित्त पापहन कल्पवृक्षदान दक्ष भक्त रक्ष रक्ष मां। ये पठन्ति विघ्नराज भक्तिरक्तचेतस स्तोत्रराजमेन सोप मुक्तशुद्धचेतस ईप्सितार्थं वृद्धिसिद्धि मन्त्रसिद्धभाषिता प्राप्नुवन्ति ते गणेश पादपद्मभाविताः। इति गणेशलीलास्तुति समाप्ता। आद्रिराज ज्येष्ठ पुत्र हे गणेश विघ्नहन पद्मयुग्मदन्तललड्डू पात्रमाल्यहस्तक सिंहयुग्मवाहनस्थ भालनेत्रशोभित कल्पवृक्षदानदक्ष भक्त रक्ष रक्ष मां। एकदन्त वक्रतुण्ड नागयज्ञसूत्रक सोमसूर्य वहिमेय मानमातृनेत्रक रत्नजालचित्रमाल भालचन्द्रशोभित कल्पवृक्षदानदक्ष भक्त रक्ष रक्ष मां। वह्नि सूर्य सोमकोटि लक्ष तेजसाधिक द्योतमान विश्वहेति विचिवर्गभासक विश्वकर्तृ विश्वभर्तृ विश्वहर्तृवन्दित कल्पवृक्षदानदक्ष भक्त रक्ष रक्ष मां। स्वप्रभावभूतभव्य भाविभावभासक कालजालबद्ध वृद्ध बाललोकपालक रिद्धि बुद्धि वृद्धि भुक्ति मुक्तिदायक कल्पवृक्षदानदक्ष भक्त रक्ष रक्ष मां। मूषकस्थविघ्नभक्ष रक्तवर्णमाल्यधृन मोदकादिमोदितास्य देववृन्दवन्दित स्वर्णदिसुपुत्र रौद्ररूप दैत्यमर्दन कल्पवृक्षदानदक्ष भक्त रक्ष रक्ष मां। ब्रह्म शम्भु विष्णु जिष्णु सूर्य सोमचारण देवदैत्य नागयक्ष लोकपाल संस्तुत। ध्यानदान कर्म धर्म युक्त शर्मदायक कल्पवृक्षदान दक्ष भक्त रक्ष रक्ष माम्। आदिशक्तिपुत्र विघ्न राजभक्त शङ्कर दीनानाथ दीनलोक दैत्य दुःखनाशक अष्टसिद्धिदान दक्ष भक्तवृद्धिदायक कल्पवृक्षदान दक्ष भक्त रक्ष रक्ष माम्। शैव शक्ति सांख्य योग शुद्धवादि कीर्तित बौद्ध जैन सौर कार्म पांचरात्र तर्कित वल्लभादिशक्ति युक्त देवभक्त वत्सल कल्पवृक्ष दान दक्ष भक्त रक्ष रक्ष माम्। देवदेव विघ्ननाश देवदेव संस्तुत देवशत्रुदैत्यनाश जिष्णुविघ्नकीर्तित भक्तवर्ग पापनाश बुद्ध बुद्धिचिन्तित कल्पवृक्षदान दक्ष भक्त रक्ष रक्ष माम्। हे गणेश लोकपाल पूजितांघ्रियुग्मक धन्यलोक दैन्यनाश पाशराशिभेदक रम्य रक्त धर्म सक्त भक्त चित्त पापहन कल्पवृक्षदान दक्ष भक्त रक्ष रक्ष माम्। ये पठन्ति विघ्नराज भक्तिरक्तचेतस स्तोत्रराजमेन सोप मुक्तशुद्धचेतस ईप्सितार्थमृद्धिसिद्धि मन्त्रसिद्धभाषिता प्राप्नुवन्ति ते गणेश पादपद्मभाविताः। इति गणेशलीलास्तुति समाप्ता। आद्रिराज ज्येष्ठ पुत्र हे गणेश विघ्नहन पद्मयुग्म दंतल लड्डू पात्र माल्य हस्तक सिंहयुग्म वाहनस्थ भाल नेत्र शोभित कल्पवृक्षदान दक्ष भक्त रक्ष रक्ष माम्।